శుభోదయం. ఈరోజు మనము కర్మయోగం నుండి 8వ శ్లోకం నేర్చుకుందాము. నియతం కురు కర్మత్వం కర్మజ్యాయో హ్యకర్మణః శరీరయాత్రాపి చ తేన ప్రసిద్ధేద కర్మణః. భావము: కాబట్టి నీవు శాస్త్రవిహిత కర్తవ్య కర్మలను నిర్వర్తించాలి. ఎందుకంటే పనులు చేయటం అనేది ఊరికే ఉండడము కన్నా ఉత్తమమైనది. క్రియాకలాపములను విడిచిపెట్టడం వలన శరీర నిర్వహణ కూడా సాధ్యం కాదు. నియతం నియతం కురు కురు కర్మ కర్మ త్వం త్వం నియతం కురు కర్మ త్వం నియతం కురు కర్మ త్వం కర్మ కర్మ జ్యాయో జ్యాయో హ్యకర్మణః హ్యకర్మణః कर्मज्यायो ह्यकर्मणः कर्मज्यायो ह्यकर्मणः नियतं कुरु कर्मत्वं कर्मज्यायो ह्यकर्मणः नियतं कुरु कर्मत्वं कर्मज्यायो ह्यकर्मणः शरीरयात्रापि शरीरयात्रापि च ते ते शरीरयात्रापि च ते शरीरयात्रापि च ते न प्रसिद्ध्येत् अकर्मणः प्रसिद्ध्येद कर्मणः प्रसिद्ध्येद कर्मणः न प्रसिद्ध्येद कर्मणः न प्रसिद्ध्येद कर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः नियतं नियतं कुरु कुरु कर्म कर्म त्वं त्वं नियतं कुरु कर्म त्वं नियतं कुरु कर्म त्वं कर्म कर्म ज्यायो ज्यायो ह्यकर्मणः ह्यकर्मणः कर्मज्यायो ह्यकर्मणः कर्मज्यायो ह्यकर्मणः नियतं कुरु कर्म त्वं कर्मज्यायो ह्यकर्मणः नियतं कुरु कर्म त्वं कर्मज्यायो ह्यकर्मणः शरीरयात्रापि शरीरयात्रापि च ते ते शरीरयात्रापि च ते शरीरयात्रापि च ते न प्रसिद्ध्येत् प्रसिद्ध्येत् अकर्मणः अकर्मणः प्रसिद्ध्येद कर्मणः प्रसिद्ध्येद कर्मणः न प्रसिद्ध्येद कर्मणः न प्रसिद्ध्येद कर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः नियतं कुरु कर्म त्वं नियतं कुरु कर्म त्वं कर्मज्यायो ह्यकर्मणः कर्मज्यायो ह्यकर्मणः शरीरयात्रापि च ते शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः न प्रसिद्ध्येद कर्मणः नियतं कुरु कर्म त्वं कर्मज्यायो ह्यकर्मणः नियतं कुरु कर्म त्वं कर्मज्यायो ह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः नियतं कुरु कर्म त्वं कर्मज्यायो ह्यकर्मणः नियतं कुरु कर्म त्वं कर्मज्यायो ह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः नियतं कुरु कर्म त्वं कर्मज्यायो ह्यकर्मणः
नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः